നമ്മൾ സ്ത്രീകൾ അനുഷ്ഠിക്കുന്ന തിരുവാതിര വ്രതം ഉമാമഹേശ്വര പ്രീതിക്ക് വേണ്ടിയുള്ളതാണ് ഉമാമഹേശ്വരന്മാരെ സ്തുതിച്ചു കൊണ്ടുള്ള സ്തോത്രങ്ങൾ ചൊല്ലി വേണം തിരുവാതിര വ്രതം ആരംഭിക്കാനും അവസാനിപ്പിക്കാനും ആ ഒരു ഉമാമഹേശ്വര സ്തോത്രമാണ് ഇന്നിവിടെ ചൊല്ലുന്നത് नमः शिवाभ्यां नवयौवनाभ्यां ना परस्पराश्लिष्टबुर्धराभ्यां नागेन्द्रकन्या वृषकेतनाभ्यां नमो ना नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्याम् नमस्कृदाभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुगाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् वृषवाहनाभ्यां विरिञ्जिविष्णुविन्द्रपूजिताभ्यां विभूतिपाडीरविलेपनाभ्याम् नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पदिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिवन्दिदाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्याम् परमौषधाभ्याम् पञ्चाक्षरी पञ्जररञ्जिदाभ्यां प्रपञ्चसृष्टिस्थितिसंहृदाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अदिसुन्दराभ्याम् अत्यन्तमासक्तः हृदम्बुजाभ्याम् अशेषलोकैकहि नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्गाळकल्याणवबुर्धराभ्यां कैलासशैलस्थितदेवदाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अशुभावभ्याम् अशेषलोकैकविशेषिदाभ्याम् अकुण्ठिताभ्यां श्रुतिसंस्तुताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रचिताभयाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्गाभमुखाम्बुजाभ्याम् नमो नमः शङ्कर पार्वभ्यां नमः शिवाभ्यां जनमोहनाभ्यां जरामृदित्रा सविवर्जिदाभ्यां जनार्दनाब्जोद्भवपूजिदाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्यच्छदा मल्लिकदामभृद्भ्यां शोभावदीशान्दवदीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्याम्

നമോ മ ശങ്കര പാർവതിഭ്യം ഈ സ്ത്രോത്രം ചൊല്ലുന്നതിലൂടെ എല്ലാവർക്കും ഉമാമഹേശ്വരന്മാരുടെ ഉണ്ടാകട്ടെ എന്ന് പ്രാർത്ഥിക്കുന്നു